इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। अद्य राष्ट्रं भारतीय संविधानस्य शिल्पकारस्य डॉक्टर भीमराव अम्बेडकरस्य 34-तमस्य जन्मजयन्त्युत्सवस्य शुभावसरे श्रद्धाञ्जलिम् अर्पयति। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री, लोकसभा अध्यक्षः च संसत्परिसरे बाबासाहेब अम्बेडकरस्य प्रतिमायै पुष्पाञ्जलिं समर्पितवन्तः। प्रधानमन्त्री नरेन्द्र मोदी डॉक्टर अम्बेडकरस्य जन्मजयन्त्यवसरे हरियाणा राज्ये बहूनां परियोजनानाम् आधारशिलां स्थापितवान्। तेनोक्तं यत् सर्वकारस्य नीतयः अम्बेडकरस्य न्यायपथम् अनुवर्तन्ते। केन्द्रीय गृहमन्त्री अमितशाहः नवदिल्ल्याम् अखिल भारतीय फॉरेन्सिक विज्ञान शिखर सम्मेलनस्य उद्घाटनं कृतवान्। तेनोक्तं यत् सर्वकारः देशस्य न्यायव्यवस्थां जनकेन्द्रितां वैज्ञानिकीं च कर्तुं प्रयतते। देशात् पलायितः हीरकव्यापारी मेहुल चोकसी इत्येषः बेल्जियम नगरे आरक्षकैः निगडितः। रष्यादेशः भारतेन सह सामरिकसम्बन्धं गभीरं कर्तुं स्वस्य प्रतिबद्धतायाः पुष्टिं कृत्वा संयुक्तराष्ट्रसङ्घस्य सुरक्षापरिषदः स्थायी सदस्यतायाः कृते भारतस्य समर्थनं पुनश्चाकरोत्। अपि च शरसन्धान प्रतिस्पर्धायां भारतस्य धीरज बोम्मदेवरा अद्य प्रातः अमेरिका देशस्य फ्लोरिडा नगरे 25,200 शरसन्धान विश्वचषक प्रतिस्पर्धायां कांस्यपदकं प्राप्तवान्। अथ वार्ताः विशदीकृत्य। अद्य राष्ट्रं भारतीय संविधानस्य शिल्पकारस्य डॉक्टर भीमराव अम्बेडकरस्य 34-तमस्य जन्मजयन्त्युत्सवस्य शुभावसरे श्रद्धाञ्जलिम् अर्पयति। अस्मिन् अवसरे देशे सर्वत्र अनेके कार्यक्रमाः आयोजिताः सन्ति। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी, लोकसभा अध्यक्षः ओम बिरला इत्यादिभिः सह अनेके केन्द्रीय मन्त्रिणः अथ अन्ये च गणमान्याः अद्य संसत्परिसरे बाबासाहेब अम्बेडकरस्य प्रतिमायै पुष्पाञ्जलिं समर्पितवन्तः। राष्ट्रपतिः द्रौपदी मुर्मुः देशवासिभ्यः डॉक्टर भीमराव अम्बेडकरस्य जन्मदिवसस्य शुभकामनाः दत्तवती अथ उक्तवती यत् बाबासाहेबः स्वस्य प्रेरणादायकजीवने अत्यन्तकठिनतां सम्मुखीकृत्यापि अद्वितीय परिचयस्य निर्माणं कृतवान्। स्वस्य असाधारणैः उपलब्धिभिः विश्वे सम्मानं च अर्जितवान्। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यदेकत्र राष्ट्रं बाबासाहेब अम्बेडकराय श्रद्धाञ्जलिम् अर्पयति तदन्यत्र तस्य आदर्शाः सर्वकारस्य कृते मार्गदर्शनं कुर्वन्त्येव। सः अद्य हरियाणा राज्यस्य हिसार नगरे डॉक्टर अम्बेडकरस्य जन्मदिवसावसरे जनसभां सम्बोधयन्नासीत्। प्रधानमन्त्रिणा उक्तं यत् विगत 11 वर्षेभ्यः बाबासाहेबस्य जीवनं, तस्य संघर्षः, तस्य कालातीतः सन्देशश्च सर्वकारस्य यात्रायाः आधारशिला अस्ति। संविधान निर्माता बाबा साहब का जीवन, उनका संघर्ष, उनका जीवन संदेश हमारी सरकार की 11 साल की यात्रा का प्रेरणा स्तंभ बना है। हर दिन, हर फैसला, हर नीति बाबा साहब आम्बेडकर को समर्पित है। प्रधानमन्त्री हिसारतः अयोध्यानगरं प्रति वाणिज्यिक विमानयानस्य कृते हरितध्वजं प्रदर्श्य अद्य हिसार विमानस्थानके टर्मिनल 2 इत्यस्य आधारशिलां स्थापितवान्। प्रधानमन्त्रिणा उक्तं यत् बाबासाहेबस्य मन्त्रस्यानुरूपं कार्यं कुर्वन् भगवतः श्रीकृष्णस्य भूमितः भगवतः रामस्य अयोध्यापर्यन्तं विमानस्थानानि आरब्धानि, विमानयानानि आरब्धानि सन्ति। श्रीमोदी अवदत् यत् सः गर्वितः वर्तते यत् हरियाणा राज्यं विकसित भारतस्य संकल्पस्य पूर्तये गभीरतया कार्यं करोति।
2014 से पहले देश में 74 एयरपोर्ट थे। सोचिए 70 साल में 74। आज देश में एयरपोर्ट की संख्या 150 के पार हो गई है। देश के करीब 90 एरोड्रम उड़ान योजना से जुड़ चुके हैं। 600 से अधिक रूट पर उड़ान योजना के तहत हवाई सेवा चल रही है। नवसंशोधित वक्फ विधेयकस्य विषये वदता प्रधानमन्त्रिणा उक्तं यत् अन्यायपीडितानां मुस्लिम विधवानाम् असंख्यानि पत्राणि सर्वकारेण प्राप्तेः परम् एतासां व्यथाः श्रुत्वा वयम् अवगतवन्तः यत् विधौ परिवर्तनम् अत्यन्तम् अपेक्षते। नए प्रावधानों से वक्फ की भी पवित्र भावना का सम्मान होगा। मुस्लिम समाज के गरीब और पसमानदा परिवारों, मुस्लिम महिलाओं, खास करके मुस्लिम विधवाओं को, मुस्लिम बच्चों को उनका हक भी मिलेगा और भविष्य में उनका हक सुरक्षित रहेगा। प्रधानमन्त्री श्रीमोदी 1,000,कोटितोऽप्यधिकरूप्यकाणां दीनबन्धु छोटुराम तापविद्युत् संस्थानस्य 800 मेगावाट् विद्युत् एककस्य मुकरबपुरस्य उच्चदावयुतस्य जैवेन्धन संयन्त्रस्य अथ भारतमाला परियोजनान्तर्गतं 14 किलोमीटरात्मक रिवाड़ी सहराज मार्ग परियोजनानाम् आधारशिलां च स्थापितवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषायतन्त्रांशे अपि उपलब्धो भविष्यति। गृहमन्त्री अमितशाहः उक्तवान् यत् नरेन्द्रमोदी सर्वकारः देशस्य न्यायव्यवस्थां जनकेन्द्रितां वैज्ञानिकीं च कर्तुं प्रयतते। अद्य नवदिल्लीनगरे अखिल भारतीय फॉरेंसिक इति न्यायिक विज्ञान शिखर सम्मेलनं सम्बोधयन् श्रीशाहः अवदत् सर्वकारेण सुनिश्चीयते यत् न्यायम् इच्छन्तः जनाः समये न्यायम् अथ न्यायप्राप्तेः सन्तुष्टिं च प्राप्नुयुः। सः अब्रवीत् यत् भारतीय न्यायिक व्यवस्थायाः मुख्योद्देश्यं वर्तते यत् सुरक्षित सक्षम भारतस्य निर्माणम्। सः उक्तवान् यत् भारतीय न्यायप्रणाल्याः 3 आपराधिक विधेयकाः 21तमस्य शताब्देः बृहत् न्यायिक परिवर्तनं वर्तते। नए कानून के अंदर हमने टेररिज्म को भी डिफाइन किया है। वॉइस लॉग, डिजिटल वॉइस मेल, उसको भी स्थान दिया है। बीएनएसएस में ऑडियो वीडियो रिकॉर्डिंग, फोरेंसिक साक्ष्य की वीडियोग्राफी, पूछताछ के दौरान डिजिटल रिकॉर्ड को भी कानूनी आधार देने का हमने काम किया है। पुलिस, प्रोसिक्यूशन और न्यायिक व्यवस्था तीनों जगह पे हमने समय मर्यादाएं तय कर निश्चित अवधि के अंदर न्याय मिलने की प्रक्रिया को सुनिश्चित किया है। देशात् पलायितः हीरकव्यापारी मेहुल चोक्सी इत्येषः बेल्जियम नगरे आरक्षकैः निगडितः। एकस्मिन् प्रतिवेदने उक्तं यत् सः शनिवासरे केन्द्रीय अन्वेषण अभिकरणस्य आग्रहेण गृहीतः सम्प्रति कारागारे वर्तते। पंजाब नेशनल बैंकर्स इत्यस्य ऋणप्रवञ्चना प्रकरणे चोक्सी इत्येषः वाञ्छितः वर्तते। मुम्बई न्यायालयेन चोक्सी विरुद्धं निर्गतस्य 2 निगडन अनुमत्योः विषये आरक्षकैः उल्लेखानन्तरं सः निगडितः। वित्तराज्यमन्त्री पंकज चौधरी इत्यनेन उक्तं यत् चोक्सी इत्यस्य निगडनम् अतीव महती उपलब्धिः वर्तते। सः अवदत् प्रधानमन्त्रिणा श्रीमोदिना पूर्वमेव उक्तं यत् ये जनाः निर्धनानां धनानि लुण्ठितवन्तः तैः जनानां धनानि प्रत्यर्पणीयानि सन्ति। रशियादेशः भारतेन सह सामरिकसम्बन्धं गभीरं कर्तुं स्वस्य प्रतिबद्धतायाः पुष्टिं कृत्वा संयुक्तराष्ट्रसंघस्य सुरक्षापरिषदः स्थायी सदस्यतायाः कृते भारतस्य समर्थनं पुनश्चाकरोत्। शरसन्धान प्रतिस्पर्धायां भारतस्य धीरज बोम्मदेवरा अद्य प्रातः अमेरिकादेशस्य फ्लोरिडा नगरे 25,200 शरसन्धान विश्वचषक प्रतिस्पर्धायां कांस्यपदकं प्राप्तवान्।
आईपीएल इत्येतस्यां 20-20 क्रिकेट मालिकायाम् अद्य लखनऊ नगरस्य एकाना क्रिकेट क्रीडाङ्गणे चेन्नई सुपर किंग्स इत्येतत् दलं लखनऊ सुपर जायंट्स इत्यमुं दलं सम्मुखीकरिष्यति। अवधेयं वर्तते यत् क्रीडायाः प्रसारणं सायं 7:30 भविष्यति इति वार्ताः।